अत्रे पुत्रतया पुरा त्वमनसूयायां हि दत्ता विदो जातशिष्य निबन्धतन्द्रितमनाः स्वस्तश्चरन् कान्तया दृष्टो भक्ततमेन हे हयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय दधिथ स्वेनैव चान्ते वदम् सत्यं कर्तुम् अतार्जुनस्य च वरम् तच्छक्तिमात्रानतम् ब्रह्मद्वेषी तदाखिलम् नृपकुलम् हन्तुम् च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वम् रेणुकायाम् हरे रामो नाम तदात्मजेषु अवरजः पित्रोरदाः सम्मदम् लब्धाम्नाय गणश्चतुर्दशवयाः गन्धर्वराजे मनाक् आसक्ताम् किल मातरम् प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसोदरैः सममिमाम् चित्वाथ शान्तात् पितुः तेषाम् जीवनयोगमापिथ वरम् माता च ते अदाध्वरान् पित्रा मातृमुदे स्तवावृतवियद्धेनोः निजादाश्रमात् प्रस्थायात भृगोर्गिरा हिमगिरा वाराध्य गौरीपतिम् लब्ध्वा तत्परशुम् तदुक्तदनुजच्छेदी महास्रादिकम् प्राप्तो मित्रम् अथा कृतव्रणमुनी प्राप्यागमः स्वाश्रमम् आखेटोपगतो अर्जुनः सुरगवी सम्प्राप्त सम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गां क्रेतुम् सचिवम् न्ययुङ्क्त कुधिया तेनापि रुन्दन् मुनिप्राणक्षेप सरोष गोहत चमूचक्रेण वत्सो हृतः शुक्रो जीवित तातवाक्यचलित क्रोधोऽथ सख्या समम् बिभ्रद्यात महोदरोपनिहितम् चापम् कुठारम् शरान् आरूढः सह वाहयन्त्रिकरथम् माहिष्मतीम् आविशन् वाग्भिः वत्समदाशुशीक्षितिपतौ सम्प्रास्तुताः सङ्गरम् पुत्राणामयुतेन सप्तदशभिः अक्षौहिणीभिः महासेनानिभिः अनेकमित्रनिवहैः
व्याजृंबितायो धनः सद्यः त्वत्ककुटार बाण विलदन् निशेष सैन्योत्करो भीति प्रदृत नष्टशिष्टतनयः त्वाम् आपतत् हे हयः लीलावारित नर्मदा जलवलत् लंकेश गर्वापः श्रीमद्बाहु सहस्रमुक्त बहुशस्त्रास्त्रम् निरुन्धन्नमुम् चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वाम् मुदा ध्यायन्तम् चित सर्वदोषमवदीहि सोगात् परं ते पदम् भूयोमर्षित हेहयात्मजः गणैः ताते हते रेणुका आज्ञानां हृदयं निरीक्ष्य बहुशो कोरं प्रतिज्ञां वहन् ध्यानानीतरथायुधः त्वमकृता विप्रदृहः क्षत्रियान् दिच्छक्रेषु कुठारयन् विशिखयन् निक्षत्रियां मेधिनी तातो जीवनकृत् नृपालककुलम् त्रिसप्त कृत्वोजयन् सन्तर्प्यात समन्त पञ्चकमः रक्तौ हृदौ गे पितॄन् यज्ञेक्ष्वामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णोमुम् निहनिष्यतीति शमितो युद्धात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्र भूभृति तपस्तन्वन् पुनर्मज्जिता गोकर्णावलि सागरेण धरणीं दृष्ट्वार्तितः तापसैः ध्याते श्वासधृतानलास्त्रचकितम् सिन्धुम् स्रुवक्षेपणात् उत्सायोर्धृतकेरलो भृगुपते वातेश संरक्षमाम् नारायण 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 नारायण